ॐ नमो भगवते वासुदेवाय। दशमस्कन्धः अथाष्टपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच। एकदा पाण्डवान् द्रष्टुं प्रतीतान् पुरुषोत्तमः इन्द्रप्रस्थं गतः श्रीमान् युयुधानादिभिर्वृतः। दृष्ट्वा तमागतं पार्थ मुकुन्दमखिलेश्वरम् उत्तस्थुर्युगपद्वीराः प्राणामुख्यमिवागतम्। परिष्वज्याच्युतं वीरा अङ्गसङ्गहतैनसः सानुरागस्मितं वक्त्रं वीक्ष्य तस्य मुदं ययुः। युधिष्ठिरस्य भीमस्य कृत्वा पादाभिवन्दनं फाल्गुनं परिरभ्याथ यमाभ्यां चाभिवन्दितः। परमासन आसीनं कृष्णमनिन्दिता नवोढाव्रीडिता किञ्चित् क्षणैरेत्याभ्यवन्दत। तथैव सात्यकिः पार्थैः पूजितश्चाभिवन्दितः। निशसादासनेऽन्ये च पूजिताः पर्युपासत। पृथां समागत्य कृताभिवादनस्तयातिहार्द्रार्द्रदृशाभिरम्भितः। आपृष्टवास्तां कुशलं सहास्नुषां पितृस्वसारं परिपृष्टबान्धवः। तमाह प्रेम वैक्लव्य रुद्धकण्ठाश्रुलोचना स्मरन्ती तान् बहून् क्लेशान् क्लेशापायात्मदर्शनं। तदैव कुशलं नोऽभूत् सनाथास्ते कृता वयं। ज्ञातिन्नः स्मरता कृष्ण भ्राता मे प्रेषितस्त्वया। न तेऽस्ति स्वपरभ्रान्तिर्विश्वस्य सुहृदात्मनः। तथापि स्मरतां शश्वत् क्लेशान् हंसि हृदि स्थितः। युधिष्ठिर उवाच। किं न आचरितं श्रेयो न वेदाहमधीश्वर। योगेश्वराणां दुर्दर्शो यन्नो दृष्टः कुमेधसाम्। इति वै वार्षिकान् मासान् राज्ञा सोऽभ्यर्थितः सुखं जनयन्नयनानन्दमिन्द्रप्रस्थौकसां विभुः। एकदा रथमारुह्य विजयो वानरध्वजं गाण्डीवं धनुरादाय तूणौ चाक्षयसायकौ। साकं कृष्णेन सन्नद्धो विहर्तुं विपिनं वनं बहुव्यालमृगाकीर्णं प्राविशत्परवीरः। तत्राविध्यच्छरैर्व्याघ्रान् सूकरान् महिषान् रुरून् शरभान् गवयान् खड्गान् हरिणान् छससल्लकान्। तान्निन्युः किङ्करा राज्ञी मेध्यान् पर्वण्युपागते। त्रिट्परीतः परिश्रान्तो बिभत्सुर्यमुनामगात्। तत्रोपस्पृश्य विशदं पीत्वा वारिमहारथौ कृष्णौ ददृशतुः कन्यां चरन्तीं चारुदर्शनाम्। तामासाद्य वरारोहां सुद्विजां रुचिराननां। पप्रच्छ प्रेषितः सख्या फाल्गुनः प्रमदोत्तमां।
का त्वं कस्यासि शुश्रोणि कुतोऽसि किं चिकीर्षसि मन्ये त्वां पतिमिच्छन्तीं सर्वं कथय शोभने। कालिन्द्युवाच अहं देवस्य सवितुर्दुहिता पतिमिच्छति विष्णुं वरेण्यं वरदं तपः परममास्थिता नान्यं पतिं वृणे वीर तमृते श्रीनिकेतनं तुष्यतां मे स भगवान् मुकुन्दो नाथ संश्रयः। कालिन्दीति समाख्याता वसामि यमुनाजले निर्मिते भवने पित्रा यावदच्युतदर्शनं तथा वदद्गुडाकेशो वासुदेवाय सोपितां रथमारोप्य तद्विद्वान् धर्मराजमुपागमत्। यदैव कृष्णः सन्दिष्टः पार्थानां परमाद्भुतं कारयामास नगरं विचित्रं विश्वकर्मणा भगवांस्तत्र निवसन् स्वानां प्रियचिकीर्षया अग्नये खाण्डवं दातुमर्जुनस्यास सारथिः सोऽग्निस्तुष्टो धनुरदात् धयाञ्छ्वेतान् रथं नृप अर्जुनायाक्षयौ तूर्णौ वर्म चाभेद्यमस्त्रिभिः मयश्च मोचितो वह्निः सभां सख्य उपाहरत् यस्मिन् दुर्योधनस्यासीत् जलस्थलदृशिभ्रमः स तेन समनुज्ञातः सुहृद्भिश्चानुमोदितः आययौ द्वारकां भूयः सात्यकिप्रमुखैर्वृतः अथोपयेमे कालिन्दीं सुपुण्यर्पृक्ष ऊर्जिते वितन्वन् परमानन्दं स्वानां परममङ्गलम् विन्दानुविन्दावावन्त्यौ दुर्योधनवसानुगौ स्वयंवरे स्वभगिनीं कृष्णे सक्तां न्यसेधतां राजाधिदेव्यास्तनयां मित्रविन्दां पितृष्वसुः प्रसह्य हृतवान् कृष्णो राजन् राज्ञां प्रपश्यताम्। नग्नजिन्नाम कौसल्य आसीद् राजातिधार्मिकः तस्य सत्याभवत्कन्या देवी नाग्नजिती नृप न तां सेकुर्नृपावोढुमजित्वा सप्तगोवृषान् तीक्ष्णशृङ्गान् सुदुर्धर्षान् वीरगन्धासहान् खलान् तां श्रुत्वा वृषजिल्लभ्यां भगवान् सात्वतां पतिः जगाम कौसल्यपुरं सैन्येन महतावृतः स कौसलपतिः प्रीतः प्रत्युत्थानासनादिभिः अर्हणेनापि गुरुणा पूजयन् प्रतिनन्दितः वरं विलोक्याभिमतं समागतं नरेन्द्रकन्या चकमे रमापतिं भूयादयं मे पतिराशिषुमलाः करोतु सत्या यदि मे धृतो व्रतैः यत्पादपङ्कजरजः शिरसा बिभर्ति श्रीराब्जजः सगिरिशः सह लोकपालैः लीलातनुः स्वकृतसेतुपरीप्सये सः
काले दधत् स भगवान् मम केन तुष्येत्। अर्चितं पुनरित्याह नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणि किमल्पकः। श्रीशुक उवाच तमाह भगवान् हृष्टः कृतासनपरिग्रहः मेघगम्भीरया वाचा सस्मितं कुरु नन्दन। श्रीभगवानुवाच नरेन्द्रयाच्ञा कविभिर्विगर्हिता राजन्यबन्धोर्निजधर्मवर्तिनः तथापि याचे तव सौहृदेच्छया कन्यां त्वदीयां न हि शुल्कदावयम्। राजोवाच कोऽन्यस्तेभ्यधिको नाथ कन्यावर इहेप्सितः गुणैकधाम्नो यस्याङ्गे श्रीर्वसत्यनपायिनी। किं त्वस्माभिः कृतः पूर्वं समयः सात्वतर्षभ पुंसां वीर्यपरीक्षार्थं कन्यावरपरीप्सया। सप्तैते गोवृषा वीर दुर्दान्ता दुरवग्रहाः एतैर्भगनाः सुबहवो भिन्नगात्रा नृपात्मजाः। यदि मे निगृहीताः स्युस्त्वयैव यदुनन्दन वरो भवानभिमतो दुहितुर्मे श्रियः पते। एवं समयमाकर्ण्य बद्ध्वा परिकरं प्रभुः आत्मानं सप्तधा कृत्वा न्यगृह्णाल्लीलयैव तान्। बद्ध्वा तान् दामभिः सौरिर्भग्नदर्पान् हतौजसः व्यकरसल्लीलया बद्धान् बालो दारुमयान् यथा। ततः प्रीतः सुतां राजा ददौ कृष्णाय विस्मितः तां प्रत्यगृह्णात् भगवान् विधिवत् सदृशीं प्रभुः। राजपत्न्यश्च दुहितुः कृष्णं लब्ध्वा प्रियं पतिं लेभिरे परमानन्दं जातश्च परमोत्सवः। शङ्खभैर्यानकाने दुर्गीतवाद्यदुजाशिषः नरा नार्यः प्रमुदिताः सुवासः स्रगलङ्कृताः। दशधेनुसहस्राणि पारिबर्हमदाद्विभुः युवतीनां त्रिसहस्रं निष्कग्रीवसुवाससाम्। नवनागसहस्राणि नागाच्छतगुणान् रथान् रथाच्छतगुणानश्वा नश्वाच्छतगुणान् नरान्। दम्पतीरथमारोप्य महत्या सेनयावृतौ स्नेहप्रक्लिन्नहृदयो यापयामास कोसलः। श्रुत्वैतद्रुरुधुर्भूपा नयन्तं पथि कन्यकां भग्नवीर्याः सुदुर्मरसा यदुभिर्गोवृषैः पुरा। तानस्यतः शरभ्रातान् बन्धुप्रियकृदर्जुनः गाण्डीवीकालयामास सिंहः क्षुद्रमृगानिव। पारिबर्हमुपागृह्य द्वारकामेत्यसत्यया रेमे यदूनां वृषभो भगवान् देवकीसुतः। श्रुतकीर्तेः सुतां भद्रा
मुपये मे पितृष्वसुः कैकेयीं भ्रातृभिर्दत्तां कृष्णः सन्तर्दनादिभिः सुतां च मद्राधिपतेर्लक्ष्मणां लक्षणैर्युतां स्वयंवरे जहारैकः ससुपर्णः सुधामिव अन्याश्चैवं विधा भार्याः कृष्णस्यासन् सहस्रशः भौमं हत्वा तन्निरोधा दाहिताश्चारुदर्शनाः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमहिषयुद्वाहो नामाष्टपञ्चाशत्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।